కానీ పేర్లు నమోదు చేయించుకున్నటువంటి గృహస్థులు మరియు ప్రత్యక్ష మాధ్యమంలో వీక్షిస్తున్నటువంటి గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పవలసిందిగా కోరుతున్నాం. శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మ అంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహంకారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు.
स्मृतिरति पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्नवं प्राणानायम्य ओं भूः ओं भुवः ओं स्वः ओं माः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं आपोज्योतिरसामृतं ब्रह्म भूर्भुवस्वरम् अस्यां शुभदोऽस्य देवस्य भवतो नारायणस्य ह्यःपदे बृहत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं थण्डिलपरिधिपरिस्नः सर्वोत्तन्तर्वशुद्धं शान्तत्थं सपुण्यावाचकर्म ऋषि आदौ निर्विघ्नेन विसक्षेणाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये ओं धारासुप्तशिष्मांशेषु सरत्सरत्सर्वोर्देषु अभोबृह्णन् प्रतिपादेश्ये घृणामृत्ताकं शर्म शर्म इदमापस्वा शुतमा शान्ता शान्तमाश्वा शुतमा पूता पुतमा पुण्याः पुण्यतमा मेध्या मेध्यतमां तां दशाः पूता ब्रह्मपवित्रेण पुता सूर्यसरस्वती आपोपायितुं सर्वं विश्वाभूतान्यापः प्राणापापः पशुआपो नमापो सम्राडापो विराडापस्वराडापच्छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवतापो भूर्भुवस्वरापोम् अस्मिन् कुम्भेऽङ्गासिरित्रावाहयामि एतेषदम्बरणे सहस्रं ज्ञापाजाभिधाः पुत्रा तेभ्यो निन्द्रस्वितोतु विष्णुर्विश्वे देवामुञ्चन्तमधुसुस्त्या वर्णमावाहयामि प्रेयसमावाहयामि रक्तां ब्रदरमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वरुणस्यैदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि एते प्लवस्त्रत्रयाभरण उपवीतपुष्पगन्धधूपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थलं पुण्यं भावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिनः करिष्यमाणसकर्मणनिरुज्ञानसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं दर्बाहुं शङ्खचक्रसमन्वितं ज्याप्तिं सङ्केतं सुस्पर्धवाहनं पूर्वाषाढोद्भवं देवं दक्षिणां समर्चयेत् आग्नेयस्माद्दामेत्वाश्येदात्तं यतोत्सम्भोः वैराजन्ते सुतन्निधत्तां प्रेष्यावदिशोभुरानामनादि यामे स्थान् दातु ओं भोः पद्माकर्णेशक्षेणमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामेज्यामावाहयामि तत्पत्नी सुस्सक्षेणस्येदमासं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणा तस्मान् ज्ञानुभासेत कर्मणान् विघ्नशान्ते आरम्भे कर्मणान् पुष्टे विज्ञानान् परिसमाप्य च कुर्यात् सुविहारस्य विश्वक्सेनस्य पूजनं भगवद्ब्रह्मनाथः पुण्यः पुण्यां वाचयिष्ये ओं वाच्यतां सुपुण्याहं करोमि कुरुष्वास्तप्रोक्षतम् अस्तु प्रजापतिप्रेतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु आयुधेयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु आयुधेयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु आयुधेयः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः अन्तरतो विष्णुचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुरुचक्रमे त्रयधानदेवतं समूढवस्य भागं सुरे त्रीणि पदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्नि विष्णोः कर्माणि वसुते यतोः वृतानि वस्वसि इन्द्रस्य युज्यसखः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवीव चक्षुरातनं तद्व्यप्रासवन्यवोजार्ध्रभागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा शरीरस्य प्रेङ्गं सुते द्रविणोदा विरोधेषण्णो द्रविणोधारास्ते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कुर्वीतोपविशं यदा वै सूर्यवदेति नक्षत्रं नैति यावत् तत्सूर्यागच्छेत् तदहन्यं पश्येत् तावत् कुर्यात्कार्ये स्यात् पुण्याः यवकुरुते ओं भूः अद्य पूर्वोक्त्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं तण्डिलपरिभिस्नाश्रोत्तन्त्रविशुद्धत्वं शान्तत्वं सपुण्यावाचर्मणि पुण्यां ब्रह्मतो अब्रह्मतो पुण्यां कर्मणोऽस्तु कर्मण पुण्यां ब्रह्मतो अब्रह्मतो पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रह्मतो अब्रह्मतो पुण्यां कर्मणोऽस्तु स्वस्तिरेन्द्रोऽर्धस्वास्तिनः पूषा श्वेदाः स्वस्तिनस्तार्क्षरिष्टनेमि स्वस्तिरो बृहस्पतिर्ददातु ओं भूः अतिपूर्वोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं तण्डिलपरिभिस्नाश्रोत्तन्त्रविशुद्धत्वं शान्तत्वं सपुण्यावाचर्मणि स्वस्तिं ब्रह्मतो अब्रह्मतो कर्मणे स्वस्ति कर्मणे स्वस्तिं ब्रह्मतो अब्रह्मतो कर्मणे स्वस्ति कर्मणे स्वस्तिं ब्रह्मतो अब्रह्मतो कर्मणे स्वस्ति वृद्ध्यास्माभ्यनं स्वं सद्यां तरन्देवमितधैर्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवें सदस्य वीराः ओं भूवति पुरोत्मिष्टायां स्यां
श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिभिस्नादि सर्वतन्त्रपशुद्धं शान्तत्वं सुपुण्यावाचमणि वृद्धिं भ्रन्तो अभ्रन्तो कर्मरुद्धताङ्गं वृद्धिं भ्रन्तो अभ्रन्तो कर्मरुद्धताङ्गं वृद्धिं भ्रन्तो अभ्रन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्टामयो भोस्तानम् ऊर्जेदादन महेरणाय चक्षुषे योपस्मदमारुदस्तस्य भार्यदेनः उशतीरिव मातरः तस्मारङ्गमाभूयस्य क्षयाय जन्मधः आपो जनेधाजनः हिरण्यवर्णाश्च्यः पावकायः जातः कस्य भोजाः सुन्द्रः अग्नियागर्भन्धद्रैविरोपास्तानापसगुस्वाना भवन्तु पवमानस्वर्जनः पवित्रेण विचर्षणिः यः पोता समनात्मा पणन्तु मा देवजनाः पणन्तमनवोधिया पणन्तु विश्वायुवः जातवेदः पवित्रवति पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कतुम्रणु येन देवाः पवित्रेण आत्मानं पुनदेस्ताः तेन सहस्रधारेण पवमान्यः पुनन्तमां प्राजापत्यं पवित्रं शताद्यामुगं हिरण्मयं तेन ब्रह्मविदाभयं पूतं ब्रह्म पुनीमहे इन्द्रस्य नीतिः सहमापनातु सोमस्वस्त्यावरणसमीच्या यमो राजा प्रवणाभिः पुनात्मा जातवेदामूर्जयन्त्वापनातु तत्संयोरावृणीमहे गाते यज्ञाय गाते यज्ञपदये दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभिषिजं शन्नोस्तद्विदे शञ्चतुष्पदे ओम शांति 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 प्राचाहन्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्ति समासाः पितरा मार्जयन्तां प्रदीक्षाहन्ति शीघ्रः पशुवा मार्जयन्तां उदीहीच्छान्तिश्चा भोषदयो वनस्पतयः मार्जयन्ताम् ऊर्ध्वाजाम् इति यज्ञसंवत्सरो यज्ञमतिर्मार्जयन्ताम् अथोदराधरैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतां हीयान् आत्मा गुहायां नीतोऽस्यन्तो तमः कथं वत्सद्वीतशोको धातुप्रसादान् महिमानमीशं वास्तोष्पदे प्रत्यानि यस्मान् स्वाविश्वानमिव भवानः यत्ते महे परिजन्नाशस्वस्यन्ये तद्वदे सञ्चतुष्पदे वास्तोष्पदे शग्मया संसदाते सक्षेमहि शरण्या गातमत्याः आवह क्षेमोते गेवरन्नो यूजं पादस्वस्तभिस्सदानः अमीवः वास्तोष्पदे विश्वारूपाण्याभिषन् सखा सेवेदिनः अनोरणीयान् महतो महीयान् आत्मा गुहायां नीतोऽस्यन्तो तमः कथं वत्सद्वीतशोको धातुप्रसादान् महिमानमीशं सप्तः प्राणाः प्रभवन्ति सप्ताः सप्ताच्च समिधः सप्तजिह्वाः सप्त इमे लोकाय शरन्ति प्राणाः गुहास्यां निहिताः सप्त सप्त अतः समुद्रागिर्यत् सर्वे छान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वामोषधयोरसाश्च तेनेषु भूता तिष्ठत्यन्तरात्मा वर्णान्मा सक्षनान्मः पुनः पाद्याचं सर्प्यामि वर्णान्मा सक्षनान्मा यथाभासा गुडोभारं निवेदयामि ताम्बूलं सर्प्यां सुवर्णपुष्पक्षणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
प्रतिहरदेवतपूजां च करिष्ये। ॐ शुचीवो हव्यां षण्णान् सत्तान्तं सर्जतां स्वयं भरग्रीं तीं दाय नागराजमावाहयामि साशेषमावाहयामि शेषमावाहयामि अनन्तमावाहयामि। प्रतिहरदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरिः ॐ। स्वस्ति नः वीतां विष्णुनाभः स्वस्ति देवी जनर्मः स्वस्ति पूषां सरोदादनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्ति हे वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्ति हे स्वस्ति आदित्यासो भवन्तनः विश्वे देवानोः अद्या स्वस्ति वैश्वानरो विसर्गज्ञ स्वस्ति देवाः वन्त्रिभुवः स्वस्ति स्वस्ति नः रुद्रः पात्वं वसः स्वस्ति मित्रावरुणः स्वस्ति पथ्यैरेवति स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नः इति कृधि स्वस्ति पन्था मुनिचरेम सूर्या चन्द्रमसामिव वनथताघ्नता जानता सङ्गमेमहि स्वस्ति नन्दार्क्षमरिष्टनीं महद्भूतं वायुसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्यसानावुपारुहेम हम हों च माङ्गिरा सञ्जयञ्ज स्वस्त्यात्रेयं मनसा साक्षं प्रेतपाणिशरणं प्रपद्ये सुसं बाधे स्वयन्नोऽस्तु शुभगं शुभम्।
होमोत्सकर्माङ्गम् आहारहोमकर्म ऋषि ॐ यतोन्विन्द्रं स्तवाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाः रुद्धांशं शुद्धाशीर्वाहान्मक्तु मयि देवाद्रेण माजन्ता मय्या शिरस्तमयि देवहूतिः पूर्वेष्टास्यां तन्वासुवीराः मह्यै जन्तव्यानहव्यागोतसत्यामनसोम्यस्तु येन मानिगाहं कथमर्चनाहं विश्वे देवासो अधिवोचता मे उद्ध्वन्यमानमस्यामि ध्यां वाप्मानं यजमानस्यान्तु शिवानः सन्तः परिदर्शस्य सन्नामता पृथिवी तोगजाता जातवेद भुवनश्रेतैः तपसो निश्यतेः अग्निमश्रद्धादेव्यवागं शमीगर्भार्जनेन व्यामयो भूः गतः प्रतीको घृतिकाण्डग्नि गते समिद्धोगतमस्यान्नम् उपावरोहजानन् आयुः प्रजाग्मरिमस्मादेः श्रोतीति अनोद्रोणे तेन मन्यस्वानुतेन मन्यस्वा देवसवितः प्रसुवा ब्रह्मजज्ञानं ब्रह्मसाद्विसीमस्रचो वेणावः सबुद्ध्याब्मा सुविष्टा सहस्रजन्मतशिवः ब्रह्माणमावाहयामि प्रजाजमावाहयामि पितामहमावाहयामि हिरण्यर्भावाहयामि ब्रह्मस्येतरमासनं सोमो धेनुं सोमार्वन्तमासं सोमो वीरं कर्मणि ददातु साधन्यं चकं सभेयं पितृश्रवणं योदा तस्मै सोमभू सोमावाहयामि ज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येतरमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यतन्नागस्पृष्टयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमांशदेः ओं प्रोक्षा सोमप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यतन्नागस्पृष्टयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमानं च धेहि ओं प्रोक्षा पवित्रेः स्तो वैष्णव्येस्थो यज्ञेस्थो वायुभूतेस्थो विष्णोर्मनसा भूतेस्थो यज्ञस्य पावनेस्थः परशरस्य पवित्रेः स्थ वैष्णव्यो देवसवितापसवना त्वच्छद्रेण पवित्रेण वसोत्सूर्यस्तरस्मेरापो देवीरग्रे भुवोग्रीं यज्ञं नेताग्रे यज्ञपतिं दत्तयुष्माणिन्द्रो तुत्तूर्ये यूयमिन्द्रमुनिध्वं तूर्ये प्रोक्षितास्ता विष्णवे दक्षिणता विष्णुस्तुपसि पश्चिमस्ता दत्तां देवेभ्यः विष्णुस्तुपसि श्रुतासि घृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्तस्व ब्रह्मण्णपः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावर्धयतन्नागस्पृष्टयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमानशतेहि ॐ प्रणय सोमपः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावर्धयतन्नागस्पृष्टयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमानशतेहि ॐ प्रणया दक्षप्रदो ब्राह्मण तिथ्येन प्रजातमावाहयामि इन्द्रमावाहयामग्निमावाहयामि सोमावाहयामग्निमावाहयामि सोमावाहयामग्नि सोमावाहयामि प्रजातमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतमावाहयामि रुद्राणावाहयामि अभवस्पृश्य ओं श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि ऐत्यानावाहयामि विष्णुमावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदः सोमावाहयामि उपासनयज्ञमावाहयामि यज्ञदेवदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनपामिन्द्राष्टनपामग्नेष्टनपां सोमाष्टनपाग्नेष्टनपां सोमाष्टनपाग्नि सोमाभ्यां ज्येष्ठनपां प्रजापतिष्ठनपां ब्रह्मणेष्टनपां इन्द्राष्टनपां सुभ्योष्टनपां मरुद्भ्योष्टनपामि रुद्रेभ्योष्टनपामि अभावस्पृश्य ओं श्री महाविष्णुवेष्टनपां मित्राष्टनपां वरुणाष्टनपां आदित्येभ्योष्टनपां शुभ्याष्टनपां भूषणेष्टनपामि कक्षाष्टनपां कक्षद सोमाष्टनपामि उपासनयज्ञाष्टनपां विश्वेभ्यो देवेभ्योष्टनपामि सर्वदेवेभ्यो ष्टनपामि आद्यन्त्रिप्रतिश्रयामि तिरन्त्रिप्रतिश्रयामि अग्ने ज्योतिषि समितस्य स्वाहा अमृतं सुवारणंसि अन्ततं वृक्षान्तरतारातयः प्रतिष्ठं वृक्षप्रतिष्ठारातयः चिक्वस्वाप्ना त्वच्छद्रेण पवित्रेण वसोत्सूर्यसरस्वती स्वाहा वाक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण वसोत्सूर्यसरस्वती स्वाहा देवस्तास्विदाप्ना त्वच्छद्रेण पवित्रेण वसोत्सूर्यसरस्वती स्वाहा अक्षता च चरिभिर्मामे अग्निष्ठया धेनः सन्तु एका च च नीतं च प्रेतं च अर्भुतं च निर्भुतं च समुद्रश्च मध्यन्तान्तश्च अपराधश्च मामे अग्निष्ठया धेनः सन्तु हिमाय नमः निरधे नमः वर्णाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेसे नमः सहोत्से नमः वरप्रसे नमः पंक्तिरासे नमः विसर्पणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः ऐतेन मन्यस्वा नमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः पशुवा षष्ठसहस्राहाण्यतमक्षमर्भरमाणया ऐन्द्रियत्मा आत्माजातवेदस्तेनेतुस्यवधैर्येत्वधैर्यास्मान् प्रजापतिब्रह्मोत्सेनान्नाद्येन समेधया अस्मिन् अवपासनाडुण्डे ब्रह्मन् समर्थम् आधास्ये
आधस्व समेधे स्वाहा वाव्यादाग्नेयान्तं प्रजापते स्वाहा नित्यादेशानान्तम् इंद्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशोमाभ्यः स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपोपस्पृश्य ओं श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्वभ्यः स्वाहा भूषणे स्वाहा कक्षाय स्वाहा कक्षदेव सोमाय स्वाहा औपासनेज्ञाय स्वाहा यज्ञदिष्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सु स्वाहा ओं भूर्भो सु स्वाहा तेनमगुस्थाः सरस्तेनमगुस्थाः देवसवितप्रासावीः ओं भूतिविरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनं वैवाहिकोत्सकर्माङ्गम् आघारभमान्ते सर्वमन्त्रविर्यातृणात्प्राश्तात्मतो देवादिविष्णु मोष्ये ऐतेन्मन्यस्वा अनुमतेन्मन्यस्वा सरस्तेन्मन्यस्वा देवसवितप्रसुवा ओं मतो देवाहुन्तरदो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रयधानि देवतं समूढमस्वागं श्रेय स्वाहा त्रीणि पदा चक्रमे विष्णुगोपादाभ्यः अतो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि विसदेतोः व्रतानि विससे इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन्सूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो पुण्यवोजार्ध्रुवागं दत्सविन्दते विष्णोर्जत्पुरं पदग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सु स्वाहा ओं भूर्भो सु स्वाहा ऐतेनमगुस्थाः नमतेनमगुस्थाः सरस्तेनमगुस्थाः देवसवितः प्रासावीः नारायण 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 नी नाममे गतिक नारायण नी नाममे गतिक కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతిక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతిక కోరికలు మాకు కొనసాగుటకు నారాయణ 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 పై ముందట భవజలధి పై ముందట భవజలధి దాపు వెనుక చింతాజలధి పై ముందట భవజలధి దాపు వెనుక చింతాజలధి చాపలము నడుమ సంసార జలధి చాపలము నడుమ సంసార జలధి ఏపయేది ఇవి తెగనీదుటకు చాపలము నడుమ సంసార జలధి తేపయేది ఇవి తెగనీదుటకు నారాయణాని నామమే గతిక కోరికలు మాకు కొనసాగుటకు నారాయణ నారాయణ మోదః ప్రమోదానందః ముష్కయోనితస్వః తథైవ కామ్యసద్రవ్యాణి దక్షిణానాం ప్రతిగృహే घृणाहि घृतवती सवितराधिपत्यै पयस्सुतेरन्तिराशानोऽस्तु
ध्रुवादिशां विष्णुपत्निहोरास्येषा सहसोयामनोता बृहस्पतिर्मातरिस्रोतवायुः सन्धुवाना वाता अधिनो कृणन्तु इष्टं वो दिवो वरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी श्रौतस्मार्तादिकं कर्म निखिलं यनसूत्रितं तस्मै समस्तवेदार्थविदे विखनसे नमः श्रुतस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्त्यतकं शुद्धं वन्दे श्रीविखनोर्नवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या परिविशक्त्या अभ्रेमणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कारमहदव्यक्ताख्य सप्तावर्णेरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराह कूर्मानन्ताष्टदिग्गरोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सप्तपातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षड्लोकानाम् अधोभागे महानारायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामनकुमुदाञ्जन पुष्पदन्तसार्वभौम सुप्रतीकाख्याष्टदिग्दण्डसुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवती इति अष्टदेवपुरी विराजिते इन्द्राग्नि यमनिरुति वरुणवायुकुबेरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकचलवलयिते लवणेक्षुसुरासर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णोपरिवृते जम्बूप्लक्षकुचक्रौञ्च सागतान्मणिपुष्कराकाख्य सप्तद्वीपद्वीपिते माहेन्द्रमणय सह्यदृक्तमदृक्तमद्विन्दपर्यात्राख्य सप्तकुलपर्वतविराजिते भारतकिम्पुरुषहारीलावृतभद्राश्वकेतुकमालकरमणकगुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 विस्तीर्ण भूमंडले 1,00,000 विस्तीर्ण जम्बोद्वीपे दंडकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेकजन्मसु ह्य जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धिकेषु रहसि प्रकाशे च आवृत अनावृत महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशपरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधमादिसङ्घातप कालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कतराचैर्वसहस्रावसाने एकैकतिलापरिणक्रमेण सर्वराष्ट्रपकरसंहितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रिणीकृताग्निष्ठोमद्राप्ताप्तोर्याम शान्तवनवाजपेयपौण्डरीकाश्वमेधादि शतक्रतपुण्यफलावाप्त्यर्थम् आमोदप्रमोदसम्मोदवैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूह अन्तर्यामि अर्चावतारस्वरूपरुणैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टाद्युक्तगृह कन्यादानकल्पोक्ता कन्यादानमहादानं करिष्ये अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रकरापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गिरदबारहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्विता भारद्वाजगोत्रोद्भवस्य परव्यूह अन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणोर्नप्त्रे आङ्गिरदबारहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्विता भारद्वाजगोत्रोद्भवस्य जगत्कारणभूतस्य
మూఢప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయకర్మణో ఖ్యాతివశాద్ ఉత్పత్తిస్థితిరే కారణభూతస్య శ్రీమహావిష్ణోः పరవాసుదేవశర్మణः పౌత్రాయ ఆంగీరస బృహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతాగణ నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీమహావిష్ణోः ఆదినారాయణశరణः పుత్రాయ ఆంగీరస బృహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణభూషితాయ కౌస్తుభాలంకృతాయ దివ్యపీతాంబరధరాయ నిజావతారాయ స్వర్ణగరుడవాహనారూఢాయ అచింత దివ్యాద్భుత నిత్యయౌవన స్వభావలావణ్య తేజోరత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాశో జాతాయ శ్రీ శ్రీనివాసస్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామధర్మణ సకల వేదాధ్యాయినీం భార్గవచ్చవనప్నువానారువేదరపంచార్షే పురాణిత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సరాంగనా సంసేవిత పాదారవిందాం శ్రీమహావిష్ణోः వక్షస్థల నివాసినీం అనంతగుణాత్కాం భృగో సంకల్పనీయాం భార్గవీం ఉత్తరఫల్గునీ నక్షత్రే కన్యారాసు జాతాయాం శ్రీదేవీ నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి ఋగ్యజుస్సామధర్మణ సకల వేదాధ్యాయినీం కాశ్యపావత్సారణైధ్రత్రయార్షే ప్రవరాణిత కాశ్యపసగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగనా సంసేవిత పాదారవిందాం శ్రీమహావిష్ణోः అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాసో జాతాయాం శ్రీభూదేవీ నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి కన్యాం కనకసంపన్నాం కనకాభరణైరుదాం దాస్యాం విష్ణువే తుభ్యం బ్రహ్మలోకం జగీర్ష్యా సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రయచ్ఛామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూపా సాద్గుణ్యः సర్వదేవతాः ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాభృతిः కన్యాదానసమూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు.
ప్రజాపతిస్తోమకం రాజానమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అథ సీతా సావిత్రీ సుమంగళీర్యం మధురిమాగం సమేదపశ్యత సౌభాగ్యమత్వై దత్తాయాదాస్తం విపరేతన శ్రియే జాతశ్రియానిర్యాయ శ్రియంబయోచరదృభ్యో దదాతి శ్రియంబసానామృతత్తమాయన్ భవంతి సత్యా సమిధాం దద్రౌ మాంగళ్యం తంతునానేన లోకరక్షణ హేతవే కంఠే భద్రామి సుభగే రక్షత్వం భువనత్రయం శ్రీదేవ్యై నమః మాంగళ్యధారణ సమూర్తోస్తి భవంతో మహాంతో న గృహ్ణంతు సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. ప్రజాపతిస్తోమకం రాజానమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అథ సీతా సావిత్రీ సుమంగళీర్యం మధురిమాగం సమేదపశ్యత సౌభాగ్యమత్వై దత్వాయాధాస్తం విపరేతన మేధినీ దేవి వసుంధరా స్యాత్ వసుదా దేవి వాసవీ బ్రహ్మవర్చసః పితॄణాం శ్రోత్రం చక్షుర్మణః మాంగళ్యం తంతునానేన లోకరక్షణ హేతవే కంఠే బధ్నామి సుభగే రక్షత్వం భువనత్రయం భూదేవ్యై నమః మాంగళ్యధారణ సమూర్తోస్తి భవంతో మహాంతో న గృహ్ణంతు సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. చూచి చూచి నీ పెండికి సోవాన పాడిముగాక నీ చేతలిట్టివని మేమించగలమా చూచి చూచి నీ పెండికి సోవాన పాడిముగాక నీ చేతలిట్టివని మేమించగలమా చెక్కులు నొక్కివు నీవు సెలవుల నవ్వీను ఆపి ఎక్కువలు మీలోనివి ఎట్లు తెలుసు చెక్కులు నొక్కివు నీవు సెలవుల నవ్వీను ఆపి ఎక్కువలు మీలోనివి ఎట్లు తెలుసు తొక్కివు పాదాలు నీవు కొరకని మొక్కిను ఆపి తొక్కివు పాదాలు నీవు కొరకని మొక్కిను ఆపి పక్కన నీ భావాలు ఏరుపరచగలమా పక్కన నీ భావాలు ఏరుపరచగలమా చూచి చూచి నీ పెండికి సోవాన పాడిముగాక నీ చేతలిట్టివని మేమించగలమా ఐదేను మనస్వానమతేను మనస్వాసరస్తేను మనస్వా దేవ తపస్వా అగ్నిరే తపసమో దేవతానాగం సోహస్య ప్రజాం శ్రుతమతి భాషాత్
तदेकं राजावनुन् मनितां धेग्स्त्रीवत्रहन्नरोधात् स्वाहा इमामग्निस्त्राताङ्गारभत्य प्रजां च समितिवाशात् तदेकं राजावनुन् मनितां धेग्स्त्रीवत्रहन्नरोधात् स्वाहा इमं मे वर्णस्देहमुद्वाचमर्या त्वां वत्सराचके स्वाहा तत्त्वायां ब्रह्मणा वन्दमानस्ताशाः स्तेजमानोभिर्भिः अहेडमानवर्णेः बोद्धरिं समानाय प्रमोचये स्वाहा तन्नोऽग्निवर्णस्य विद्वान् देवस्येडवयाश्रेष्ठाः यजिष्ठावनितमस्व जानं विश्वाद्वेषागं सुप्रमुक्तत् स्वाहा तत्तन्नोऽग्नेयमो भवति निस्यावसौविष्टौ अवयक्ष्णोवर्णमृणाणो विहिम्डीं सुहोनयति स्वाहा तमग्नेयास्यासन्मनसायतः अयासन् हव्यमूषे यानो देवे जग् स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवः स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवदेवतः प्रासावीः ॐ भू अतिपुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेनं निस्वा नुतेनं निस्वा सरस्तेनं निस्वा देवदेवतः प्रसवा इमां लाजान् आज्ञाभिगाज्य इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणिमन्यतां यन्नार्यबभ्रूते अग्नौ लाजानवपन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोषदेनाग्मसेनोत्तर्जन्यस्य सुष्मेणोदस्थामृतागम् अनु विश्वाब्दत्वयाब्जं धाराब्दन्या इव अतिगाहे महिद्विषः इमां राजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां तदग्निरणमन्यतां यन्नार्यबभ्रूते अग्नौ राजानवपन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोषदेनागुम्भसेनोत्पर्जन्यस्य सुष्मेणोदस्थामृतागम् अनु विश्वावदत्वया भुजं धाराभुजन्या इव अतिगाहे महिद्विषः इमां राजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां तदग्निरणमन्यतां यन्नार्यबभ्रूते अग्नौ लाजानवपन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोषदेनागुम् असेनोत्तर्जन्यस्य तस्मेनोदस्थामृतागुम् अनु विश्वाभुदत्वया भुजं धारावदन्या इव अतिगाहे महिद्विषः ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवः स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासावीः ॐ भूः अतिपुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं सर्वप्रायश्चात्मतो देवद्वैष्णुं होष्यैतेन मुनिस्वानतेन स्वादितपस्वा ॐ मतो देवाहुन्तविष्णुचक्रमे पृथिव्या सप्तां विस्वाहा इदं विष्णुचक्रमे त्रिधानि देवदं समूढं स्वां श्रेय स्वाहा त्रीणिपदाचक्रमे विष्णुगपादाभ्यर्धर्मान् धारयन् स्वाहा विष्णोः कर्मानुसेतोऽवृतानुसेन्द्रस्य स्वाहा तद्विष्णोः परमपदं स्थापसन् सूर्यः दिव्यचक्षादग् स्वाहा तद्यप्रासनिमोजार्ध्वान्तस्मिन् ते विष्णुरत्नपदग् स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवः स्वाहा ऐते नमगस्थाः नमते नमगस्थाः स्वस्ते नमगस्थाः प्रासावीः ॐ भूतिपुरोत्तमुष्टायां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाप्रसिद्धमुष्टातन्त्रं करिष्ये ऐते निस्वा नमते निस्वा स्वस्ते निस्वा दिवसप्सवा यदस्य कर्मणो तिरिदमिद्यान्योनिभाकरम् अग्निश्रेष्ठं करोतु स्वाहा अग्नेः षष्ठगते स्वताहुतादीनां कामान् समुद्रित्रे स्वाहा अग्नेः स्वाहा अग्नेनादाय स्वाहा अग्नेनपदे स्वाहा प्रापदे स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो तदाभ्यः स्वाहा सर्वत्रैवाष्टं सर्वत्रैवानष्टं देवतमस्मै स्वाहा अग्नेः षष्ठगते स्वाहा वास्तुपदे नमः वास्तुपदे स्वाहा जन्मात्मनाम् इन्दाभूदग्निस्पनरः जातवे जावचस्य स्वाहा पुनरग्निचक्षुरात्मनिन्द्रबृहस्पतिः पुनन्व्याश्राजं जक्षात्मक्षो स्वाहा इष्टेभ्यः स्वाहा वशिष्ठेभ्यः स्वाहा वीर्यदृष्टे स्वाहा निष्कृत्यै स्वाहा दिवराध्यै स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रायुतमत्याश्रम वशष्कृतमर्तिनोः अग्नि
अतिरिक्तं कर्मण क्षयनं ज्ञप्रमाण प्रतिनिधि कल्पयन् स्वाहा कृता देवान् स्वाहा तेजोस्तेजोमय देहि स्वाहा यमस्देवं तेर्मे भाय स्वाहा सूर्यदेव चक्षुमे भाय स्वाहा समस्देव चित्तमे भाय स्वाहा वायुर्धिमे प्राणान्मे भाय स्वाहा ब्रह्मणो धीमे बुद्धिमे भाय स्वाहा सप्तदेग्नि सप्तस्तामप्रियाणि स्तोत्रा दात्वा देवतेव निरावण स्वागतेन स्वाहा अग्निर्भुक्तं वेदर्भुक्तं देवर्भुक्तं पतिभुक्तं औषधवनस्कन्धरासस्यभुक्तं अग्निजीर्णं वेदजीर्णं देवजीर्णं पतिजीर्णं औषधवनस्पतिगन्धर्वासस्यजनक स्वाहा समन्तां भविष्यावतेन समादित्यै वसुभिः सम्मर्द्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छतु यत्स्वाहा सप्तते अग्ने समिध सप्तेक्वा सप्तश सप्तामप्रियाणि सप्तहोत्रा सप्तात्वा इति सप्तयो निरावृणस्वाघुतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो देवस्त्रिपदो ब्रह्माद्यास्त्रिपन्तां वोषदेवनस्पन्दिराजत्रिपन्तां दक्षपदा महाप्रदा महासाक्षीमसत्रिपन्तां ऐतेनम गुस्तास्तेम प्रासाभिः पवित्रं पवित्रं मे भूया स्वाहा अक्षतमक्षतेजो क्षमाम्येः चेष्टाः प्राचाः पश्चात्पदिप्नया सर्वाण्यान् समुष्य ग्रन्थिं विसृज्य अभिप्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वामापवोषधयो मृदां प्रषदयश्च दिवं गच्छततो नरुष्टिमेर्य स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्यस्तमो नमः त्र्यायुषं जमरग्नेः कश्यपस्य त्र्यायुषं तद्देवानां त्र्यायुषं कन्यास्त्र्यायुषं दीर्घायुत्वाजा बलाय कृताजा ददञ्च वर्तसे त्र्यायुषम् प्रत्येज्ञे तेजस्विनाहं तेजस्विनाहं वर्चस्वे भूयासमस्तेज्ञे हरस्तेनाहं हरस्ते भूयासं मयि मेधां मयि प्रजां मयि अग्निस्तेजो दातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योध्राजो दातु कायेन वाचा मनसेन्द्रियैर्वाध्यात्मना वा पुते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेत् समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि सर्वं श्रीभूनिरासमे श्रीनिवासार्पणमस्तु।
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. Oh